पुनः सदसदनिर्वचनीयम् अज्ञानं श्रुतिसिद्धमिति यत्पुनः सदसदनिर्वचनीयम् अज्ञानं श्रुतिसिद्धमिति इदानीं सदसदनिर्वचनीयस्य अज्ञानस्य श्रुतिसिद्धत्वं नास्ति इति प्रतिपादयति। कानिचित् श्रुतिवाक्यानि तत्र आहृत्य तेषां वाक्यानां भवदभिमत अर्थे पर्यवसानं नास्ति उच्यते। तदसत् अनुतेन हि प्रत्यूढाः इति एकं वाक्यं। तत्र अनृतशब्दः अनिर्वचनीयं प्रतिपादयति इत्युक्तं पूर्वपक्षिणा। सिद्धान्ती वदति अनृतं नाम ऋतभिन्नम् इत्यर्थः। ऋतेतरविषयो हि अनृतशब्दः। ऋतं नाम किम्? ऋतं पिबन्तौ सुकृतस्य लोके इत्यत्र ऋतम् इत्यनेन कर्मफलम् इति एकः अर्थः उक्तः इत्येव अर्थः उक्तः। ऋतं कर्मफलम् इति अर्थः उक्तः। परन्तु अत्र ऋतम् इति शब्दः कर्मवाची। तत्र ऋतं पिबन्तौ इति अस्ति कृत्वा तथा अर्थवर्णनं कृतम्, अथवा सुकृतस्य ऋतं पिबन्तौ इति अर्थवर्णनं क्रियते चेत् तदानीमपि फलपर्यन्तत्वं तत्र वक्तव्यं वर्तते। अत्र तु ऋतशब्दः पुण्यकर्मवाची। ऋतं पिबन्तौ इति वचनात् ऋतं पिबन्तौ इति वचनादिति उक्तं भाष्ये। ऋतं पिबन्तौ इति वचनं कथं तत्र नियामकं भवति? तत्र ऋतशब्दः कर्मफलपरः इति किल उक्तम् इति चेत् सुकृतस्य लोके इति तत्र उक्तम्। ऋतशब्दः पुण्यकर्मवाची इत्यत्र ऋतं पिबन्तौ इति वाक्यम् उपोद्बलति। ऋतमिति कर्मवाची, ऋतं पिबन्तौ इति वचनात् इति वर्तते भाष्ये। अत्र सुकृतस्य लोके इति वर्तमानत्वात् ऋतशब्दः पुण्यकर्मवाची इति लभ्यते। पुण्यकर्मवाची इति लभ्यते इति अर्थवर्णनं कर्तव्यं वा टीकानुसारेण इति प्रश्नः। तथैव यतः ऋतम् इति कर्मवाची अस्ति। ऋतम् इति कर्मवाची इति कथनानन्तरं ऋतं पिबन्तौ इति वचनादिति ऋतं पिबन्तौ इति वचने ऋतशब्दः कर्मफलपरः इति उक्तम्। कर्मफलपर ऋतशब्दघटितवाक्यम् अत्र कथम् उपोद्बलकं भवितुमर्हति? भवता कर्मवाची इति किल उच्यते इति चेत् तत्र श्रुतप्रकाशिकानुसारे एवं कश्चित् भ्रमः स्यात्। ऋतमिति पुण्यकर्मवाची कुत इत्यत्राह ऋतं पिबन्तौ इति अस्मिन् वाक्ये सुकृतस्य लोके इति हि उक्तमिति तत्र वदति। एवं तत्र ग्रन्थपरामर्शे पुण्यकर्मवाची इत्यत्र ऋतं पिबन्तौ इति वचनम् उपोद्बलगतया उक्तमिति श्रुतप्रकाशिकानुसारेण लभ्यते इव, परन्तु तथा नास्ति। ऋतम् इति कर्मवाची भाष्यार्थः मया उच्यते। ऋतं पिबन्तौ इत्यत्र कर्मफलं पिबन्तौ इति अर्थवर्णनं कृतं। तत्र कर्मफलं पिबन्तौ इति अर्थवर्णनं यतः तत्र आवश्यकम्, अतः अत्र ऋतशब्दः कर्मवाची। कर्मफलरूप अर्थघटकभूत कर्मवाचित्वे प्रकृते तादृशकर्मवाचित्वे ऋतं पिबन्तौ इति उपोद्बलम्। ज्ञातं वा?
भाष्यस्य अर्थः स एव। श्रुतप्रकाशिकानुसारे किं भवति कर्मवाची पुण्यकर्मवाची इत्यर्थः न तु सत्यवाची इति भावः उत इत्याह ऋतं पिबन्तौ इति अस्मिन् वाक्ये सुकृतस्य लोके इति उक्तमिति भावः इत्यस्ति। एवञ्च भ्रमः भवति सुकृतस्य लोके इति हि उक्तम् इति कथनेन सुकृतशब्दः पुण्यपरः अतः ऋतं पिबन्तौ इत्यत्र ऋतशब्दः पुण्यपरः एवञ्च प्रकृतेऽपि ऋतशब्दः पुण्यपरः इति श्रुतप्रकाशिकानुसारेण लभ्यते। तथा उच्यते चेदपि दोषः नास्ति। अथवा श्रुतप्रकाशिकाम् अननुसृत्य यथावत् वक्तव्यं चेत् ऋतं पिबन्तौ इत्यत्र कर्मफलवाचक ऋतशब्दः वर्तते। अतः प्रकृतेऽपि तादृश अर्थघटक कर्मपरत्वमेव वक्तव्यं न तु सत्यपरत्वं तस्य अर्थस्य सर्वथा अप्रसक्तत्वात् इति अपि वक्तुं शक्यते। विरोधः नास्ति। ऋतुप्रकाशिकायां किम् उक्तमस्ति ऋतम् इति कर्मवाची इत्यस्य ऋतम् इति पुण्यकर्मवाची ऋतं पिबन्तौ इति वचनात् तस्मिन् वाक्ये सुकृतस्य लोके इति वर्तते इति तत्र उक्तमस्ति। उभयथापि वक्तुं शक्यते। विरोधः नास्ति। ऋतं कर्म फलाभिसन्धिरहितं परमपुरुष आराधनवेषं तत्प्राप्तिफलम्। ऋतं नाम किं फलाभिसन्धिरहितं परमपुरुष आराधनवेषं तत्प्राप्तिफलकम्। अत्र तद्व्यतिरिक्तं सांसारिकफलं कर्म अनृतं ब्रह्मप्राप्ति विरोधी एतं ब्रह्मलोकं न विन्दन्ति अनृतेन हि प्रत्यूढाः इति वचनात् नासदासीन् नोसदासीत् तदानीम् इत्यत्रापि सदसच्छब्दौ चिदचिद्व्यष्टिविषयौ अनन्तरं भवति वाक्यं नासदासीन् नोसदासीत् तदानीं तमासीत् तमसा गूढमग्रे तमासीत् तमसा गूढमग्रे प्रकेतम् उदयशान्ति मन्त्रेषु आगच्छति। द्वितीयाष्टके वर्तते। न असदासीत् नो सदासीत् तदानीम् इति। तत्रापि किम् उच्यते सदसच्छब्दौ चिदचिद्व्यष्टिविषयौ उत्पत्तिवेलायां चिद्व्यष्टिरपि नासीत् अचिद्व्यष्टिरपि नासीत्। सत् चित् शब्दाभिहितयोः चित् अचिद्व्यष्टिभूतयोः वस्तुनोः अप्ययकाले अचित् समष्टिभूते तमशब्दाभिधेये वस्तुनि प्रलयप्रतिपादनपरत्वादस्य वाक्यस्य तम आसीदिति अग्रे वर्तते। तमः नाम अचित् समष्टिः। अत्र पाठान्तरं वर्तते चिरचित् समष्टिः इति। तमो नाम अचित् समष्टिः। मया पूर्वमेव उक्तमस्ति। अचित् समष्टिः अचित् समष्टेः चित् समष्टिः आगच्छति। चित् समष्टेः अक्षरम् इति नाम चित् समष्टेः अनन्तरम् अचिद्व्यष्टिः भवति इति उत्पत्तिक्रमः। अत्र नासदासीन् नोसदासीत् इत्यत्र चिद्व्यष्टिरपि नास्ति अचिद्व्यष्टिरपि नास्ति। किं तत्र आसीत् तमः आसीत् इति। तत्र सच्चत्यच्चाभवत् निरुक्तञ्च अनिरुक्तञ्च इति सत् शब्दस्य चतु शब्दस्य यथाक्रमं चिदचिद्व्यक्तिपरत्वमस्ति। सत्यच्छब्दाभिधेयं चिदचिद्व्यक्तिनामकं वस्तु तदानीं नास्ति इत्यर्थः। नात्र कस्यचित् सदसद् अनिर्वचनीयता उच्यते।
किन्तु सदसतोः कालविशेषे असद्भावमात्रवचनात् नासीत् इति उक्तम्। तत्कालावच्छिन्न अभावप्रतियोगित्वम् उच्यते। तत्कालावच्छिन्न अभावप्रतियोगित्व कथनेन कथं सदसद् अनिर्वचनीयत्वम् अत्र लभ्यते। मात्र सतसतातो तत्र उच्यते सदसद् भिन्नत्वं नोच्यते। न असदासीत् नो सदासीत् इत्युक्तौ कथं शाब्दबोधः लौकिकः। असत् न आसीत् इति किल अन्वयः। न असत् न सत् आसीत् इति अन्वयः नास्ति। भवता किम् उच्यते असद्भिन्नं सद्भिन्नम् आसीत् इति अन्वयः उच्यते। तदेव उच्यते भगवता। अत्र तमशब्दाभीतस्य अचित् समष्टित्वं श्रुत्यन्तराद् अवगम्यते। अक्षरम् अव्यक्तमक्षरे लीयते अक्षरं तमसि लीयते इति सुबालोपनिषदि वर्तते। सत्यं तमशब्देन अचित् समष्टिरूपायाः प्रकृतेः सूक्ष्मावस्था उच्यते। तमशब्देन अचित् समष्टिरूपा प्रकृतिः उच्यते। प्रकृतेः सूक्ष्मावस्था उच्यते। तस्यास्तु मायान्तु प्रकृतिं विद्यां माययन्तु महेश्वरम् इति मायाशब्देन अभिधानात् सूक्ष्मावस्था विशिष्टायाः प्रकृतेः अनिर्वचनीयत्वं लभ्यते किल चेत् तत्र उच्यते नैतदेवं मायाशब्दस्य अनिर्वचनीयवाचित्वं न दृष्टमिति। मायाशब्दस्य मिथ्यापर्यायत्वेन अनिर्वचनीयवाचित्वं चेत् तदपि नास्ति। नहि सर्वत्र मायाशब्दः मिथ्याविषयः। आसुर राक्षस अस्त्रादिषु सत्येष्टेव मायाशब्दप्रयोगात्। अस्त्राणि सत्यान्येव। यथोक्तं तेन माया सहस्रं तत् शम्बरस्य आशुगामिना बालस्य रक्षता देहम् एकैकशेन सूदितम् इति। अतः मायाशब्दः विचित्रार्थसर्गकराभिधायी। मायाशब्दः विचित्रार्थसृष्टिकर वस्तूनि प्रयुज्यते। प्रकृतेश्च मायाशब्दाभिधानं विचित्रार्थसर्गकरत्वादेव। अस्मान् मायी सृजते विश्वमेतत् तस्मिंष्टान्यो मायया सन्निरुद्धः। अस्मात् मायी सृजते विश्वम्। अस्मात् मायी भगवान् सृजते विश्वम्। तस्मिंश्च अन्यः मायया सन्निरुद्धः। तस्मिन् अन्यः जीवः मायया सन्निरुद्धः वर्तते। अस्मात् मायी सृजते विश्वमेतत्। अस्मादिति शब्दः किं परः प्रकृतिपरः। परन्तु लिङ्गं किम् अस्ति पुल्लिङ्गं वर्तते। तस्मिन् इत्यनेनापि प्रकृतिरेव ग्राह्या। परमपुरुषस्य च तद्वत्तामात्रेण मायित्वम् उच्यतेन अज्ञत्वेन। परमपुरुषस्यापि अज्ञत्वेन मायित्वं नोच्यते तद्वत्तामात्रेण। मायाश्रयः सः। सर्वं वस्तु भगवती वर्तते। जीवस्यैव हि मायया निरोधः श्रूयते तस्मिंश्चान्यो मायया सन्निरुद्धः इति। अनादिमायया सुप्तः यदा जीवः प्रबुध्यते इति च माण्डूक्यकारिका श्रुतिर्नास्ति। श्रूयते इति उक्त्वा अनादिमायया सुप्तः यदा जीवः प्रबुध्यते इति कथनं कथं युक्तम् इति अद्वैतिनः पृच्छन्ति। तत्र किमपि नीचे लिखितं वा? नीचे तत्र
तस्मिन् शान्यः इत्यत्रैव अस्ति अस्ति किल तत्र महाचार्यैः लिखितमस्ति महाचार्यैः लिखितं वर्तते तत्र अनादिमायया सुप्तः यदा जीवः प्रबुध्यते इति माण्डूक्यकारिकैव तथापि कैश्चित् श्रुतित्वेन उदाहरणं कृतम् इति कृत्वा श्रुतिगोष्ठ्यां प्रवेश्य व्याख्यानं क्रियते इदं वाक्यं पूर्वपक्षेपि भगवता उपात्तं वर्तते तत्र भगवता इदं सम्यक् ज्ञातं सर्वज्ञेन इदं माण्डूक्यकारिका वाक्यमेव श्रुतिर्न इति तथापि श्रुतित्वेन कथं प्रयुक्तम् इति चेत् कैश्चित् श्रुतित्वेन अभिमतम् इति कृत्वा तत्र निर्भरः न कृतः तावदेव इन्द्रो मायाभिः पुररूपयीयते इत्यत्रापि विचित्राः शक्तयः विधीयन्ते पूर्वपक्षे इन्द्रो मायाभिः पुररूपयीयते इति वाक्यमुपात्तम् अत एव हि भूरि त्वष्टेव राजति इत्युच्यते भूरि त्वष्टा इव राजते इति प्रयोगः इन्द्रो मायाभिः इत्यत्र विचित्र अनेक शक्तिः उक्ता इति बहुवचनेन लब्धम् ततः परं भूरि त्वष्टेव राजति इति भगवान् भूरि राजते त्वष्टा इति शब्दः वर्तते तस्य व्याख्यानं तु नास्ति अस्तु तत्र भगवान् तावत् राजति इत्युक्तं मायाभिभूतः राजति वा राजति इति प्रयोगः वर्तते रायं छान्दसप्रयोगः राजते राजति उभयमपि वर्तते राजुर्दीप्तो इति धातुः यद्यपि अनुदात्ते भवति राजते इति प्रयोगः इष्टः राजति इति प्रयोगः अपि वर्तते न हि मिथ्याभिभूतः कश्चित् विराजते मम माया दुरत्यया इत्यत्रापि गुणमयी इति वचनात् सैव त्रिगुणात्मिका प्रकृतिः उच्यते इति न श्रुतिभिः सदसदनिर्वचनीय अज्ञानप्रतिपादनम् इतः परम् उच्यते ऐक्य उपदेश अन्यथानुपत्या अस्माभिः किं भवति मिथ्यात्वम् उच्यते जगतः मिथ्यात्वम् उच्यते चेत् तच्च सदसद अनिर्वचनीयत्वे पर्यवस्यति इत्युच्यते अस्माभिः तत्र युक्तिः युक्ता किल सच्चेत् इत्यादिना न हि तत्त्वमसि इति जीवपरयोः ऐक्योपदेशे सति सर्वज्ञे सत्यसंकल्पे सकल जगत् सर्ग स्थिति विनाश हेतुभूते तत्शब्दावगते पनुते ब्रह्मणि विरुद्ध अज्ञान परिकल्पना हेतुभूता काचित् अपि अनुपत्तिर्दृश्यते तत्त्वमसि इत्युक्तं जीवब्रह्मणोः ऐक्यम् उक्तं ब्रह्म च सर्वज्ञं सत्यसंकल्पं सकल जगत् सर्ग स्थिति प्रलय हेतुभूतं वर्तते तत्र कल्पना हेतुभूतं किञ्चित् अज्ञानम् अस्ति इति कल्पयितुं किं निदानम् अस्ति विरुद्ध अज्ञान इति शब्दः प्रयुक्तः भगवता विरुद्ध अज्ञान इत्यस्य अर्थः सत्यसंकल्पत्वादि विरुद्ध इति अतः एव भगवता एतावन्ति विशेषणानि दत्तानि सर्वज्ञे सत्यसंकल्पे सकल जगत् सर्गस्थिति विनाश हेतुभूते इति तादृशगुणविशिष्टत्वम् अज्ञानस्य तत्र परिकल्पनायां प्रतिबन्धः इति द्योतयितुं तादृशविशेषणविशिष्टतया भगवता ब्रह्म अत्र उक्तमस्ति मया इदानीमेव उच्यते
उपरि उपरि अधिकरणेषु भगवतः निर्देशकाले बहूनि विशेषणानि भगवता तत्र प्रतिपाद्यन्ते। तानि विशेषणानि कुतः प्रतिपाद्यन्ते? ग्रन्थस्य बहुत्वं भवति, वैपुल्यं भवति, अनावश्यकं किल इति कश्चित् प्रश्नः स्यात्। तस्य प्रश्नस्य समाधानद्वयमस्ति प्रामाणिकं। तद्वयम् एकं समाधानं भवति, तत्र श्रुतिवाक्यार्थविचारः क्रियते। अधिकरणेषु श्रुतिवाक्यार्थविचारः क्रियते चेत् तत्तच्छ्रुतिप्रकरणे उक्तानि विशेषणानि अस्माभिः अनुसन्धेयानि, तदानीमेव अधिकरणार्थनिश्चयः सम्यक् भवति। तत्र कानिचन विशेषणानि तत्तच्छ्रुतिवाक्येषु उक्तान्येव भवन्ति, कानिचन अर्थाक्षिप्तानि भवन्ति। पश्यन्तु, सदैव सौम्यनवग्रासि एकमेवाद्वितीयम् इति अस्ति। छान्दोग्ये षष्ठप्रपाठकवाक्यं, तत्र सर्वज्ञत्वं सत्यसङ्कल्पत्वम् इत्यादिकं तु नोक्तं षष्ठप्रपाठके, परन्तु तत्सर्वम् आक्षिप्तं वर्तते जगत्कारणत्वेन। अतः सर्वं प्रकरणे वक्तव्यं भवतीति कृत्वा भगवता तथा उक्तमिति वैयर्थ्यं किमपि नास्ति। इदमेकं समाधानम्। अन्यदपि समाधानं, तत्सर्वम् अस्माभिः पठित्वा ज्ञातुं शक्यते किल, उपनिषत्प्रकरणं पठित्वा ज्ञातुं शक्यते किल इति प्रश्ने अन्यदपि समाधानं वर्तते। भगवद् अनुसन्धानरूपम् इदं भाष्यम्। इदं भाष्यं केवलं युक्तिशास्त्रं नास्ति, भगवतः गुणगणानाम् अनुसन्धानार्थं भाष्यं रचितम्। अधिकरणगणैः तद्गुणान् उद्गृह्णाति इति अधिकरणसारावळि। अन्यथा इदं शास्त्रं नावश्यकम्। ईक्षते नाशब्दम् इत्यत्र प्रकृतिभिन्नत्वं ब्रह्मणा उक्तम्। आनन्दमयाधिकरणे जीवभिन्नत्वं ब्रह्मणा उक्तम्। ततः परं किमर्थमिदं शास्त्रम्? उपास्यः जगत्कारणभूतः परमात्मा केचित् भिन्नः इति तदानीमेव ज्ञातं। तदनन्तरम् इदं शास्त्रं किमर्थम् इति पृष्टे एतानि अग्रिम अधिकरणानि आनन्दमयाधिकरणं, षष्ठाधिकरणं, तदुपरि वर्तमानानि 50-100 व्यर्थानि इति शङ्का क्रियेत। अधिकरणगणैः तद्गुणान् उद्गृह्णाति। सर्वगुणानुसन्धानरूपम् इदं भाष्यम्। अतएव उच्यते खलु मतं ध्यातं हृदं भूये। भाष्यं तावत् ध्यातव्यवस्तु। अतएव मतम् एतावत्पर्यन्तं वक्तुं ध्यातम् इति उक्तम्, हृदं भुजे इत्युक्तम्। विशेषः वर्तते। तर्कग्रन्थश्चेत् श्रूयते, मरणेन संस्क्रियते, अनन्तरं तत्र उपास्यते वा? न क्रियते। अत्र भवति ध्यानं क्रियते भाष्यस्य। तत्रापि हृदं भुजे इत्युक्तम्। हृदं भुजे इति कथनेन अस्य तु अत्यन्तगौरविकत्वं वर्तते, परमगौरविकत्वं भाष्यते इति अस्ति। एवञ्च काचिदपि अनुपत्तिर्नास्ति, कल्पना हेतुभूता अनुपत्तिः कापि नास्ति। कल्पनायां किमपि प्रमाणं नास्ति, अनुपत्तिर्नास्ति। तर्हि ऐक्योपदेशः वर्तते किल। शरीरभाव आश्रयतां जीवशरीरकस्य ब्रह्मणः त्वं शब्देन अभिधानात् उपन्नतरः अनेन जीवेन आत्मनानुप्रविश्य नामरूपे व्याकरवाणि इति सर्वस्य वस्तुनः परमात्मपर्यन्तस्यैव नामरूपभक्तमुक्तम्। अतः त्वं शब्दः परमात्मपर्यन्त अभिधायि। अनेन जीवेन आत्मना अनुप्रविश्य इत्यस्ति किल। अनेन जीवेन जीवशरीरकेण आत्मना मया
स्वरूपेण इति एकः अर्थः। कैश्चित् आत्मना इत्यस्य स्वरूपेण इति अर्थः, आत्मतया इत्यर्थः इति वदन्ति। परन्तु पक्षद्वयेषु आत्मतया अनुप्रवेशः एव, आत्मत्वेन अनुप्रवेशः एव। भगवान् तु अनुप्रवेशं कथं करोति? तत्र गत्वा उपविशति वा? तत्र गत्वा उपविशति वा? तथा चेत् नास्ति। भगवतः सम्बन्धः तत्र सर्वदा वर्तते। भगवत्सम्बन्धस्तु सर्वेषु वस्तुषु सर्वदा वर्तते। तर्हि अनुप्रवेशो नाम कः? अनुप्रवेशो नाम कः इति चेत् सङ्कल्पविशेषः। सङ्कल्पविशेषः तत्र गत्वा अत्र उपविशति इति नार्थः। अयं विषयः अद्वैतिभिः चिन्तितः। उपनिषद्भाष्येपि अयं विषयः षष्ठप्रपाठविवरणे उक्तः वर्तते। अनुप्रविश्य नामरूपे व्याकरणम्, तत्र अन्तर्यामित्वं तस्य अनुप्रविश्य नाम सङ्कल्प्य सङ्कल्प इति अर्थो वा इति? भो, सङ्कल्पः इति साधारणार्थः, सङ्कल्पविशेषः। अनुप्रवेशः इत्यस्य अर्थः भगवान् सर्वव्यापकः, सर्वत्र सम्बद्धः, सर्वत्र सम्बद्धः। तर्हि अनुप्रवेशो नाम कः? अनुप्रवेशो नाम सङ्कल्पविशेषः। अथवा शरीरे जीवस्य प्रवेशः, जीवद्वारा प्रवेशः। जीवद्वारा प्रवेशः इत्यत्रापि जीवद्वारा भगवान् प्रविशति इत्यस्य कोऽर्थः? शरीरमस्ति, वस्तु अस्ति, तत् जीवस्य प्रवेशं करोति। एवञ्च जीवस्य प्रवेशः भगवतः प्रवेशः नास्ति। जीवशरीर भगवानेन जीवस्य शरीरी इति कृत्वा तस्यापि प्रवेशः उच्यते। जीवः अणुः किल सिद्धान्ते, जीवः प्रविशति इति कृत्वा जीवशरीरकः परमात्मा प्रविशति। अतएव अनेन जीवेन इत्युक्तं, स्वयं प्रविशति इति नोक्तम्। तत्र अनुप्रवेशो नाम सङ्कल्पविशेषः इत्यपि वर्तते। विभुत्वस्य आत्मत्वस्य च भेदः। विभुत्वं तु व्यापकत्वम्, आत्मत्वं तु अन्तर्यामित्वम्। आत्मत्वते अस्ति वा ब्रह्मणः? ब्रह्मणः आत्मत्वम् अस्ति वा इति कथं प्रश्नः? पुनः परमात्मपर्यन्तस्यैव नामरूपभक्त्वम् उक्तम्। सर्वस्य वस्तुनः परमात्मपर्यन्तस्यैव नाम सर्वस्य वस्तुनः परमात्मपर्यन्तस्यैव अन्वयः कथं? परमात्मपर्यन्तस्यैव सर्वस्य वस्तुनः नामरूपभक्त्वम्। चेतनपदार्थः तदन्तर्यामी परमात्मा, गवादिशब्दाः परमात्मपर्यन्तवाचिनः, गवाद्याकाराः परमात्मपर्यन्तं वर्तन्ते। गोः अयम् आकारः इति न, इत्येव न, पिण्डस्य यथा अयम् आकारः, चेतनस्य अयम् आकारः भवति, तदन्तर्यामिणः परमात्मनोऽपि गवाकृतिः वर्तते। इतिहासपुराणयोरपि न ब्रह्माज्ञानवादः क्वचिदपि दृश्यते। तत्र इदमेकं प्रकरणं कठिनं न भवति, परन्तु उपवादनसापेक्षम्। इतिहासयोः पुराणेषु च ब्रह्माज्ञानवादः तत्रापि नास्ति। पुराणतत्त्वं किं भवति? श्रीविष्णुपुराणं। तत्र प्रथमतः उच्यते ब्रह्माज्ञानं नोच्यते इति। ननु ज्योतिषं श्रीविष्णुः इति ब्रह्मैकमेव तत्त्वमिति प्रतिज्ञाय ज्योतिषं श्रीविष्णुः भुवनानि विष्णुः इति ब्रह्म एकमेव इति प्रतिज्ञातम्। अनन्तरं ज्ञानस्वरूपो भगवान् यतोऽसौ इति शैल अब्धिधरादिभेदभिन्नस्य जगतः ज्ञानैकस्वरूप ब्रह्माज्ञानविजृम्भितत्वम् अभिधाय तत्र किम् उक्तं? जानीहि विज्ञानविजृम्भितानि। विज्ञानशब्दस्य अज्ञानमिति अर्थवर्णनं
पूर्वपक्षिभिः कृतं विविधं ज्ञायते अनेन इति कृत्वा विज्ञानम् अज्ञानम् इति ज्ञानैकस्वरूप ब्रह्माज्ञान विजृम्भितत्वम् अध्याय यदा तु शुद्धं निजरूपी सर्वं कर्मक्षये ज्ञानम् अपास्तदोषम् यदा तु शुद्धं निजरूपी इति ज्ञानस्वरूपस्यैव ब्रह्मणः स्वस्वरूपावस्थिति वेलायां वस्तुभेदाभावप्रदर्शनेन यदा स्वस्वरूपावस्थितिः भवति तदानीं वस्तुभेदः न भवत्येव किं भवति यदा तु शुद्धं निजरूपी सर्वं ज्ञानम् अपास्तदोषम् वाक्यमेवं वर्तते यदा तु शुद्धं निजरूपी इत्यत्र यदा तु शुद्धं निजरूपी सर्वं निजरूपी सर्व कर्मक्षये ज्ञानम् अपास्तदोषम् तदा हि संकल्पतरो फलानि भवन्ति नो वस्तुषु वस्तुभेदाः इत्यस्ति तत्र वस्तुभेदाभावः प्रदर्शितः वर्तते वस्तुभेदाभावः अज्ञानविजृम्भितः इति पूर्वम् यदुक्तं तद् स्थिरीकृतम् अनेन श्लोकेन अनन्तरं वस्तुस्ति किम् इति श्लोकः वस्तुस्ति किम् कुत्रचित् आदिमध्यपर्यन्तहीनं सततैकरूपं यच्चान्यथात्वं द्विजयाति भूयः न तत्तथा तत्र कुतो हि तत्त्वम् इति तदनन्तरं किम् उक्तं वस्तुस्तु किम् इति श्लोकेन महीघटत्वं घटतः कपालिका कपालिका चूर्णरजः सतोणुः जनैस्वकर्म स्थिमितात्मनिश्चयैः आलक्ष्यते ब्रूहि किमत्र तत्त्वं किमत्र वस्तु इति श्लोकद्वयेन किम् उक्तं तत्र वस्तु तत्र जगदुपलब्धिप्रकारेण अपि कोऽर्थः जगति पश्यतु कथम् अस्माकम् उपलब्धिः भवति जगति पश्यतु कथम् अस्माकम् उपलब्धिः भवति जगति अस्माकम् उपलब्धिः कथं भवति पूर्वं घटः आसीत् अनन्तरं कपालः भवति कपालिका भवति रजः चूर्णं भवति रजः भवति वस्तु नास्त्येव तत्र यच्चान्यथात्वं द्विजयाति आदिमध्यपर्यन्तहीनं किमपि वस्तु अस्ति वा लोके पूर्वम् आदिः मध्यं पर्यन्तम् इति रीत्या सर्वाणि वस्तूनि अवस्थाम् आपन्नान्येव दृश्यन्ते इति कृत्वा सर्वाणि न सन्त्येव जगदुपलब्धिप्रकारेणापि वस्तुभेदानाम् असत्यत्वम् उपाद्य तस्मान्न विज्ञानमृतेऽस्ति किञ्चित् क्वचित् कदाचित् द्विजवस्तु जातम् विज्ञानमेकं निजकर्मभेद विभिन्नचित्तैः बहुधा पिपेतम् इति तेन श्लोकेन प्रतिज्ञातुं ब्रह्मव्यतिरिक्तस्य असत्यत्वम् उपसंहृत्य किं प्रतिज्ञातम् आरम्भे ज्योतिंषि विष्णुः इत्यत्र ब्रह्मैकमेव तत्त्वमिति प्रतिज्ञातं तद् तस्मान्न विज्ञानमृते इत्यनेन तत्प्रतिज्ञानं समर्थितम् उपसंहृतं सर्वेषाम् असत्यत्वे सत्येव खलु ब्रह्मैकं तत्त्वमिति वक्तुं शक्यते विज्ञानमेकं निजकर्मभेद विभिन्नचित्तैः बहुधा पिपेतम् इत्यनेन ज्ञानस्वरूपे ब्रह्मणि भेददर्शन निमित्तभूतं यद् अज्ञानं तस्य मूलं निजकर्म भेददर्शन निमित्त अज्ञानमूलम् अज्ञानस्य मूलम् अथवा भेददर्शन निमित्तकं यद् अज्ञानम् इदम् अज्ञानम् अविद्यान इदम् अज्ञानम् अविद्यान भेददर्शन निमित्तकं यद् अज्ञानं नाम भ्रमः मिथ्याज्ञानं तस्य मूलं किं निजकर्म इति स्फुटीकृत्य ज्ञानं विशुद्धं विमलं विशोकम् अशेषलोभादि निरस्तसङ्गम् एकं सदेकः परमः परेशः स वासुदेवः न यतोऽन्यदोऽस्ति इति ज्ञानस्वरूपस्य ब्रह्मणा स्वरूपं विशोध्य
ज्ञानस्वरूपस्य ब्रह्मणा स्वरूपविशोधनं कृतम् सद्भाव एवं भवता मयोक्तः इति ज्ञानस्वरूपस्य ब्रह्मणः सत्यत्वमुक्तम् सद्भाव एवं भवतो मयोक्तः ज्ञानं यथा सत्यम् असत्यमन्यत् एतत्तु यत् संव्यवहारभूतं तत्रापि चोक्तं भुवनाश्रितं ते इत्यनेन किम् उक्तं ज्ञानस्वरूपं ब्रह्मैव सत्यम् अन्यत् सर्वम् असत्यम् इत्युक्तम् तत् यत् संव्यवहारभूतं भुवनाश्रितं ते इत्युक्तं किल संव्यवहारभूतम् इत्यस्य व्यावहारिकं भुवनाश्रितं तदेव उक्तम् एतत्तु यत् संव्यवहारभूतं तत्रापि भुवनाश्रितं ते ते भवते ते तव कृते तत्रापि विषये उक्तं किम् उक्तं भुवनाश्रितं यत् संव्यवहारभूतं व्यावहारिकत्वं तदपि उक्तम् अथवा सत्यत्वं व्यावहारिकं भुवनाश्रितं यत् सत्यत्वं तत् संव्यवहारभूतं व्यावहारिकम् इत्युक्तम् इति उपदेशो दृश्यते अतः एतैः ग्रन्थैः जगतः असत्यत्वमेव ज्ञायते किल चेदेतदेवं तत्र भुवनकोशस्य विस्तीर्णं स्वरूपमुक्त्वा पूर्णमनुत्वं रूपान्तरम् नैतदेवम् इत्यारभ्य पूर्वपक्षस्य निराकरणं तत्प्रकरणार्थस्य संक्षेपेण कथनं पूर्वकं भगवान् भाष्यकारः करोति तत्र पुराणे दशश्लोकी इत्युच्यते इदं प्रकरणं दशश्लोकी प्रकरणम् इति दशश्लोकाः विष्णुपुराणे द्वितीयांशे द्वादशाध्याये वर्तन्ते इति तेषां श्लोकानाम् उपादानं भावप्रकाशिकायां वर्तते एते श्लोकाः पूर्वमेव उक्ताः किं तत्र उक्तम् चेत् भुवनकोशस्य विस्तीर्णं स्वरूपम् उक्त्वा इत्यारभ्यते इत्येष सन्निवेशोऽयं पृथिव्याः ज्योतिषं तथा दीपानाम् उदधीनाञ्च पर्वतानाञ्च कीर्तितः वर्षाणाञ्च नदीनाञ्च ये च तेषु वसन्ति वै तेषां स्वरूपमाख्यातं संक्षेपः श्रूयतां पुनः इति तत्र श्लोकद्वयम् संक्षेपश्रूयतां पुनः इत्यनेन पूर्वम् अनुक्तं रूपान्तरम् उच्यते इति भाष्यकारेण उक्तमस्ति भुवनकोशस्य विस्तीर्णं स्वरूपं पूर्वम् उक्तम् दीपानाम् उदधीनां च पर्वतानां च कीर्तितः वर्षाणां च नदीनां च ये च तेषु वसन्ति वै तेषां स्वरूपम् आख्यातम् भुवनकोशस्य विस्तीर्णं स्वरूपम् इति यद्यपि भाष्ये वर्तते पुराणे तावत् तदनुबन्धिनः अपि पर्वतादयः उक्ताः तेषां स्वरूपम् आख्यातम् इत्यस्ति ततः परं संक्षेपश्रूयताम् इत्यारभ्य पूर्वम् अनुक्तं रूपान्तरम् उच्यते किं तद्रूपं चेत् यदम्बु वैष्णवः प्रायः ततो विप्रवसुन्धरा पद्माकारा समुद्भूता पर्वत अभ्यादिसंयुता इत्युच्यते तत्र चिरजन्मिश्रं जगत् तत्र चिदंशः वाङ्मनस अगोचर स्वसंवेद्य स्वरूपभेदः ज्ञानैकाकारतया अस्पृष्ट प्राकृतभेदः अविनाशित्वेन अस्तिशब्दवाच्यः तत्र यद्यपि बहवः श्लोकाः सन्ति
तेषां श्लोकानां संक्षेपः अत्र वर्तते। संक्षेपः इति भाष्यकारः स्वयमेव प्रतिपादयति। संक्षेपश्रूयता इति पुराणे वर्तते। कस्संक्षेपः इति प्रथमतः भाष्यकारेण उच्यते। जगत् चेजं मिश्रं वर्तते। तत्र चिदंशः वाङ्मनस अगोचर, वाक्च मनश्च वाङ्मनसं, वाङ्मनसे इति प्रयोगः। वाङ्मनसयोः अगोचर स्वसंवेद्य स्वरूपभेदः। स्वरूपविशेष सर्वोऽपि चिदंशस्य वाङ्मनस अगोचर, अपि च ज्ञानैकाकारता वर्तते चिदंशस्य। अस्पृष्टप्राकृतभेदः वर्तते द्वितीय अंशः। तृतीय अंशः नित्यत्वात् सर्वदा अस्तित्वात् अस्तिशब्दाभिधेयः। अचिदंशस्तु चिदंशभूत चेतनस्य कर्म निमित्त परिणामं प्राप्नोति। चेतनस्य कर्मवशेन अचिदंशस्य परिणामाः भवन्ति। अन्यथा जगतः एतादृशः परिणामः कथं भवति? इदानीं ग्रहरूपेण परिणामः, पात्ररूपेण परिणामः, वस्त्ररूपेण परिणामः, घटपटादिरूपेण परिणामः, सर्वोऽपि परिणामः अचिदंशस्य किं निमित्तकः? चेतनस्य कर्मनिमित्तकः। तन्निमित्तकः परिणामविशेषः वर्तते। यतः परिणामविशेषः वर्तते अतः विनाशी। सर्वे परिणामाः समुद्रे तरङ्गादीनाम् उत्पत्तिः तेषामपि कर्मनिमित्तं। तत्र चेतन कर्मनिमित्तका एव एते सर्वे परिणामाः। एते सर्वे परिणामाः भवन्ति इति कृत्वा अचिदंशः विनाशी इति उच्यते। विनाशित्वात् नास्ति शब्दाभिधेयः। नास्ति इत्यस्य असत् इति नार्थः। शशविषाणवत् तुच्छम् इति नार्थः। परन्तु अयं चिदंशः अचिदंशः एतदुभयमपि परब्रह्मभूतः यः परवासुदेवः तस्य शरीरत्वेन तदात्मकत्वं भजति इति कृत्वा एतद्रूपं संक्षेपेण अत्र उक्तं। संक्षेपश्रूयताम् इत्युक्तं। तत्संक्षेपः किञ्चित् अस्ति शब्दाभिधेयं, किञ्चित् नास्ति शब्दाभिधेयम्, उभयमपि परब्रह्मभूतवासुदेवशरीरम् इति यद् उक्तं, संक्षेपतः उक्तं यद् तद् अत्र भाष्यकारेण संक्षेपेण प्रथमतः एव श्रावितम्। अनन्तरं दशश्लोक्यर्थवर्णनं क्रियते भगवता प्रश्नः कः? तरङ्गादीनाम् उत्पत्तिः अपि कर्मनिमित्ता इति उक्तं। कस्य कर्म? चेतनस्य कर्म। चेतनस्य कर्म तत्र सुलभतया इदं ज्ञातव्यम्। अचिदंशस्य यः कोऽपि परिणामः भवति चेत् परिणामेन फलं यः अनुभवति तत्कर्म तन्निमित्तं भवति। यत्कार्यं यदृष्टाधीनं तद्भोगं साक्षात् परम्परया जनयत्येव इति तार्किकाः वदन्ति। अतः इदं सर्वं न्यायशास्त्रे प्रसिद्धमस्ति। उदयनाचार्येणापि उक्तमस्ति कुसुमाग्रौ आरम्भे। वृष्टिः भवति अस्मिन् नगरे, कस्य कर्मणा वृष्टिः भवति? वृष्टिर्भवति चेत् तत्फलं ये अनुभवन्ति
तेषां सर्वेषाम् अपि कर्म निमित्तं भवति। तथा हि इदानीं दशश्लोकी विवरणं यदम्बु वैष्णवकायः ततो विप्रवसुन्धरा पद्माकारा समुद्भूता पर्वताभ्यादिसंयुता इति तत्र विष्णोः शरीरत्वेन अम्बु भवति। ब्रह्माण्ड वर्तते किल अम्बु परिणामभूतं वर्तते तदपि विष्णोः कायः। विष्णुः आत्मा इति लभ्यते। अम्बु विष्णोः शरीरम् अम्बु परिणामभूतं ब्रह्माण्डमपि विष्णोः शरीरं। विष्णुः तस्य आत्मा तेन किं लभ्यते इति चेत् यद्यत् सामानाधिकरण्यं श्रुतौ दृश्यते तस्य सर्वस्यापि मूलम् अयं शरीरात्मभावः इति तत्र आरम्भे एव ज्ञापितं वर्तते। यदम्बु वैष्णवकायः इति पद्माकारा समुद्भूता पर्वताभ्यादिसंयुता वसुन्धरा सा ततो जाता अम्बुनो जाता सापि भगवच्छरीरं ज्ञातं वा? एतत् शरीरभावः किमर्थम् उक्तः चेत् अयं शरीरभावः प्रथमतः ज्ञापनीयः। शरीरभावे ज्ञाते सामानाधिकरण्यं सर्वं निरोधं शक्यते। सामानाधिकरण्यं कुत्र वर्तते? अग्रे ज्योतिंषि विष्णुः भुवनानि विष्णुः वनानि विष्णुः गिरयो दिशश्च नद्यः समुद्राश्च स एव सर्वं यदस्ति यन्नास्ति च विप्रवर्य इति सामानाधिकरण्यं वक्ष्यमाणं वर्तते। अस्मिन् शास्त्रे पूर्वमपि एतादृशशरीरत्वं बहुवारम् उक्तं। तानि सर्वाणि तद्वपुः तत्सर्वं वै हरेः तनुः स एव सर्वभूतात्मा विश्वरूपो यतः अव्ययः सर्वभूत आत्मा इति। एवञ्च शरीरभावः दशश्लोक्याम् आरम्भे उक्तः संक्षेपश्रूयताम् इत्यारभ्य उक्तः तत्पूर्वमपि बहुवारम् उक्त एव। इदं शरीरात्मभावनिबन्धनं सामानाधिकरण्यं ज्योतिंषु विष्णुः इत्यनेन उच्यते। तत्र सर्वं विष्णुत्वं यदस्ति यन्नास्ति च विप्रवद्य अस्त्यात्मकं किञ्चित् नास्त्यात्मकं किञ्चित् द्विधमेव जगत् एतत् सर्वं विष्णुवात्मकम्। इदम् अस्त्यात्मकम् इदं नास्त्यात्मकम् इति कथितं किल? तत्र नास्त्यात्मकत्वे हेतुः कः इति चेत् ज्ञानस्वरूपो भगवान् यतोऽसौ अशेषमूर्तिः न तु वस्तुभूतः ततो हि शैलाब्धि धरादिभेदान् जानीहि विज्ञान विजृम्भितानि ततो हि शैलाब्धिरादिभेदान् इति भावप्रकाशिकायाम् अस्ति। शैलाब्धिधरादिभेदान् जानीहि विज्ञान विजृम्भितानि इति श्लोकः। तेन श्लोकेन किम् उच्यते? नास्त्यात्मकत्वे हेतुरुच्यते। भगवान् ज्ञानस्वरूपः सः अशेषमूर्तिः न तु वस्तुभूतः इत्यस्य अर्थः तदेव वदति अशेष तस्य व्याख्यानं करोति अशेषक्षेत्रज्ञात्मना अवस्थितस्य भगवतः ज्ञानमेव स्वाभाविकं रूपं
न वस्तुभूतः इत्यनेन देवमनुष्यादि स्वरूपं निषिध्यते। देवमनुष्यादि रूपं भगवतः स्वाभाविकं नास्ति। यत एवं तथैव अचिद्रूपं यद् देवमनुष्यशैलाब्धिधरादिकं तत्सर्वं तद्विज्ञानविजृम्भितं। विज्ञानम् इति शब्दस्य विज्ञानम् इत्यत्र विचित्र अनुसन्धानं विविधज्ञानं विज्ञानं तस्य ज्ञानैकाकारस्य सतः देवाद्याकारेण स्वात्मवैविध्य अनुसन्धानमूला। तस्य ज्ञानैकाकारस्य सतः देवाद्याकारेण स्वात्मवैविध्य अनुसन्धानमूला विज्ञानं विविधज्ञानं। पूर्वपक्षिणा अज्ञानमिति अर्थवर्तनं विविधज्ञानं देवाद्याकारेण स्वात्मवैविध्य अनुसन्धानेन अयं ज्ञानैकाकारः भगवान् स्वात्मनि वैविध्यम् अनुसन्धत्ते। अनुसन्धानं करोति चेत् देवः मनुष्यः इत्यादि आकाराः जायन्ते। नामरूपे व्याकरणानि भगवान् अन्तः प्रविश्य जीवशरीरकः सन् भगवान् यदा अन्तः प्रविशति तदानीं देवमनुष्यादि रूपं भजते। तदर्थं सङ्कल्पः अपेक्षितः किल तस्य देवाद्याकारेण स्वात्मवैविध्य अनुसन्धानमूला। देवाद्याकार अनुसन्धानमूल कर्ममूलाः इत्यर्थः। देवाद्याकारेण अनुसन्धानं भगवान् किमर्थं करोति? कर्म अस्ति, प्रारब्धम् अस्ति। जीवस्य एवं प्रारब्धम् अस्ति। तत्र जीवस्य प्रारब्धम् अस्ति चेत् जीवस्य प्रारब्धं कर्म कश्चित् जीवः वर्तते तस्य एतादृशं कर्म वर्तते। कश्चित् जीवः वर्तते तस्य एतादृशं कर्म वर्तते। तस्य एतादृशं कर्म वर्तते। किं कर्म वर्तते जीवस्य? तस्य जीवस्य किं कर्म वर्तते? अयं देव शरीर हेतुभूतं कर्म वर्तते। तर्हि भगवान् किं करोति? अस्य एतादृशं कर्म अस्ति किल, अतः देवाद्याकारेण अहं भविष्यामि। देवाद्याकारेण भविष्यामि इत्यस्य कृत्वा देवाद्याकारेण सः जीवो भविष्यति, तद्वारा अयं भविष्यति इत्यर्थः। यतश्च अचिद्वस्तु क्षेत्रज्ञकर्मानुगुण परिणामास्पदम्, अतः तद् नास्ति शब्दाभिधेयम्। इतरत् अस्ति शब्दाभिधेयम् इति अर्थादुक्तं भवति। क्षेत्रज्ञकर्मानुगुणपरिणामास्पदं नास्ति शब्दाभिधेयम्, इतरत् अस्ति शब्दाभिधेयम् इति। तदेव विवृणोति यदा तु शुद्धं निजरूपी सर्वकर्मक्षये ज्ञानम् अपास्तदोषम् तदा हि संकल्पतरोः फलानि भवन्ति नो वस्तुषु वस्तुभेदाः इति। तत्र पश्यन्तु श्लोकार्थः। यदा एतत् ज्ञानैकाकारं परमात्मवस्तु वर्तते, देवाद्याकारेण स्वात्मनि वैविध्य अनुसन्धान मूलभूतं। देवाद्याकारेण स्वात्मनि वैविध्य अनुसन्धान मूलभूतं सर्वं कर्म यदा क्षीयते तदा निर्दोषं परिशुद्धं निजरूपी भवति। अत्र परमात्मा न वक्तव्यः इति भाति। एतत् ज्ञानैकाकारम् आत्मवस्तु इत्यत्र जीवः वक्तुं शक्यते। जीवः देवाद्याकारेण स्वात्मनि जीवात्मनि वैविध्य अनुसन्धानमस्ति खलु, तथा परमात्मनि वैविध्य अनुसन्धानमस्ति किल।
इदं सत्यं तत्र एतत् ज्ञानैकाकारम् आत्मवस्तु ज्ञानैकाकारं जीवात्मवस्तु देवाद्याकारेण स्वात्मनि वैविध्यानुसन्धानमूल सर्वकर्मक्षयात् निर्दोषं परिशुद्धं निजरूपी भवति तदा देवाद्याकार संकल्पतरोः फलानि संकल्पः समिति एकीकारे इति वैयाकरणाः पठन्ति इति कुत्रचित् उक्तमस्ति समिति एकीकारे इति शाब्दाः टीकायां वर्तते तत्र समिति एकीकारे इति अंशः अन्यत्रापि भगवता वक्ष्यते संदेहः वैश्वानराधिकरणे संदेहः इति पदमस्ति श्रौतं पदं तथैव न प्रेत्य संज्ञास्ति इति अत्र बृहदारण्यकोपनिषद्व्याख्याने वाक्यान्वयाधिकरणे तत्र सम् शब्दः तत्रापि एकीकृत्य इत्यर्थः सम् इति शब्दः अस्मिन् भाष्ये एकीकृत्य ज्ञाने एकीकृत्य इत्यर्थे प्रयुज्यते देवाद्याकारेण एकीकृत्य आत्मकल्पना संकल्पः तत्तरोः कल्पनायाः मूलं किं कर्म तत्फलभूताः तद्भोगार्थाः वस्तुषु वस्तुभेदाः न भवन्ति संकल्पतरोः एकीकृत्य अस्य ज्ञानम् एकीकृत्य ज्ञानम् आत्मनः देवाद्याकारेण एकीकृत्य ज्ञानम् वस्तुतः आत्मा ज्ञानैकाकारः तस्य देवाद्याकारेण एकीकृत्य ज्ञानं यदस्ति तस्य ज्ञानस्य मूलं किं कर्म तस्य फलं किं वस्तुनः वस्तुभेदाः वस्तुषु वस्तुभेदाः तत्तद्भेदाः एवं घटः पटः देवः मनुष्यः ब्राह्मणः क्षत्रियः इत्यादि वस्तुभेदाः तद्भोगार्थाः भवन्ति एवं वस्तुभेदाः भवन्ति चेदेव भोगाः भवन्ति ये वस्तुभेदाः न भवन्ति अत्र किञ्चित् द्रष्टव्यं पूर्वं प्रथमश्लोके भगवान् उक्तः ज्ञानस्वरूपो भगवान् इत्यत्र भगवच्छब्दः सः भगवच्छब्दः परमात्मपरः अत्र तु यदा तु शुद्धं निजरूपी इत्यत्र कश्चित् विशेषः प्रथमतः भगवान् उक्तः अनन्तरं जीवः उच्यते भगवान् उच्यते चेत् देवाद्याकारं जीववस्तुतः वस्तुतः देवाद्याकारः अचितः देवाद्याकारः जीवे भवेत् ज्ञानैकाकारस्य जीवस्य देवाद्याकारेण वैविध्यानुसन्धानं भवति वक्तुं शक्यते भगवतः अनुसन्धानमिति कथं वक्तुं शक्यते चेत् भगवान् तथा अनुसन्धानं करोति वा इति चेत् तत्र ज्ञानस्वरूपो भगवान् इत्यस्ति किल भगवतः तथा अनुसन्धानम् अस्त्येव नामरूपे व्याकरवाणी इति श्रुत्या तत्तत् रूपविशिष्टत्वं तत्तत् शब्दवाच्यत्वं च भगवान् भजते इति लभ्यते एवञ्च तादृशवैविध्यानुसन्धानं भगवता अस्ति इति वक्तुं शक्यते परन्तु ज्ञानस्वरूपो भगवान् इत्यस्ति किल तत् किमर्थम् ज्ञानैकाकारत्वं जीवस्य धर्मः यद्यपि ज्ञानस्वरूपत्वं भगवता अस्ति परन्तु ज्ञानैकाकारत्वं भगवतस्वरूपे उच्यते चेत् अव्यावर्तकम् ज्ञानैकाकाराः चेतनाः तेषां देवाद्याकाराः भवन्ति इति कथने लाभः वर्तते चेत् अत्र श्रुतप्रकाशिकायां कश्चित् विशेषः कृतः अत्र ज्ञानस्वरूपादिशब्दानां परमविशेष्यपर्यन्त अभिधायित्वेपि विशेषणविशेषणे वाक्यस्य तात्पर्यं विशेषणविशेषणे
विशेषणस्य विशेषणत्वे विशेषणं प्रति इदं विशेषणम् इत्येतत् तात्पर्यम्। अतः ज्ञानस्वरूपत्वं विशेषणभूत जीवस्यैव विधीयते। विशेषणभूत जीवं प्रति विशेषणे तात्पर्यम्। तत्र एकः विशेषणशब्दः व्यावर्तकपरः, विशेषणम् इति द्वितीयशब्दः व्यावर्तनपरः। विशेषणविशेषणे तात्पर्यम् ज्ञायते वा? अतः ज्ञानस्वरूपत्वं विशेषणभूतजीवस्यैव विधीयते। किमर्थं मया इदम् उच्यते? तत्र मीमांसान्याये प्रत्युक्तः लोहितोष्णीषाः ऋत्विजः प्रचरन्ति इति प्रसिद्धन्यायः। शयनयागे लोहितोष्णीषाः ऋत्विजः प्रचरन्ति इति तत्र ऋत्विक्प्रचारः इति क्रिया, ऋत्विजां प्रचाररूपक्रियायां लौहित्यं परम्परया तत्र विधेयम् इति उच्यते। लोहितोष्णीषाः ऋत्विजः प्रचरन्ति इत्यत्र लोहितोष्णीषः विधीयते। लोहितोष्णीषाः इत्यत्र समासार्थः ऋत्विजः प्रचारकर्मणि विधीयन्ते। ऋत्विजस्तु पूर्वं प्राप्तः, तद्विशेषणभूत उष्णीषोऽपि प्राप्तः, तत्र लौहित्यमेव विधीयते इति उच्यते। अत्रापि काठिन्यवान् यो बिभर्ति तस्मै नमः इति वर्तते श्रीविष्णुपुराणे। काठिन्यवान् यः बिभर्ति, परमात्मा काठिन्यवान् कथं भवति? विशेषणद्वारा तत्र काठिन्यम्। काठिन्यवान् यो बिभर्ति तस्मै भूम्यात्मने नमः इति भूमिद्वारा काठिन्यम् उक्तमस्ति प्रकृतमवसराः। अशेषक्षेत्रज्ञापनास्तस्य भगवतः ज्ञानमेव स्वाभाविकं रूपं शक्यते। तत्र भगवतः ज्ञानमेव स्वाभाविकम् इत्यस्ति किल? क्षेत्रज्ञात्मना अवस्थितस्य भगवतः ज्ञानमेव स्वाभाविकं रूपम् इत्यस्ति। तत्रैव सद्वारकं ज्ञानमेव स्वाभाविकं पदं ज्ञानमेव स्वाभाविकं रूपम् इति स्वाभाविकम् इति पदं प्रयुक्तमस्ति। तद् सद्वारकमेव। अत्रापि सुतप्रकाशिकायां पश्यन्तु, देवादिस्वरूपस्य क्षेत्रज्ञरूपावस्थित परमात्मा स्वाभाविकरूपत्वे प्रत्याख्याते भावप्रकाशिका। देवादिस्वरूपस्य क्षेत्रज्ञस्वरूपावस्थित परमात्मा स्वाभाविकरूपत्वे देवादिस्वरूपं परमात्मनः स्वाभाविकरूपम् इति प्रत्याख्यायते। परमात्मनः देवादिस्वरूपं स्वाभाविकम् इति प्रत्याख्याने तात्पर्यं नास्ति। क्षेत्रज्ञस्वरूपेण अवस्थितस्य परमात्मनः इदं स्वाभाविकं रूपं न भवति इति कथनेन क्षेत्रज्ञस्य इदं स्वाभाविकं रूपं न भवति इति लभ्यते। अत्र स्वात्मवैविध्य स्वात्मवैविध्य अनुसन्धान मूलाः इत्यस्ति किल? तत्र स्वात्मशब्दस्य जीवात्मा अर्थो वा परमात्मा अर्थो वा इति चेत् जीवात्मार्थः इति कथनमेव उच्यते। जीवात्मानुसन्धानमेव कर्मनिमित्तमिति वक्तुं शक्यते साक्षात्। परमात्मानुसन्धानमपि कर्मनिमित्तमेव।
उभयथापि कथने तत्र महान् दोषः नास्ति। विजृम्भितत्वं तावत् परमात्मनि एव कर्म जीवस्यैव, अत एव जीवः अहं देवः अहं मनुष्यः इति अनुसन्धत्ते। कर्म जीवस्यैव, जीवकर्मवशादेव परमात्मा अनुसन्धत्ते। जीवस्य कर्मवशात् जीवशरीरे गच्छन् परमात्मा देवाद्याकारं भजते, अनुसन्धानमपि करोति। यदा ज्ञानैकाकारम् आत्मवस्तु देवाद्याकारेण स्वात्मनि वैविध्यानुसन्धानमूल सर्वकर्मक्षयात् निर्दोषं परिशुद्धं निजरूपी भवति, तदा देवाद्याकारेण एकीकृत्य आत्मकल्पनामूल कर्मफलभूताः तद्भोगार्थाः वस्तुषु वस्तुभेदाः न भवन्ति। ये देवादिषु वस्तुषु आत्मतया अभिमतेषु भोग्यभूताः देवमनुष्यशैल आब्धिधरादि वस्तुभेदाः ते तन्मूलभूतकर्मसु विनष्टेषु न भवन्ति इति अचिद्वस्तुनः कादाचित् अवस्था विशेषयोगितया नास्ति शब्दाभिधेयत्वम् इतरस्य सर्वदा निजसिद्ध ज्ञानैकाकारत्वेन अस्ति शब्दाभिधेयत्वम् इति। प्रतिक्षणम् अन्यथाभूततया कादाचित् अवस्थायोगिनः अचिद्वस्तुनः नास्ति शब्दाभिधेयत्वम् एव इति अन्येन श्लोकेन उच्यते। तत्र पूर्वं किमुक्तं, मूलभूतकर्मसु विनष्टेषु वस्तुभेदाः न भवन्ति इति यदा तु शुद्धं निजरूपी इत्यनेन उक्तं। तत्र अस्ति शब्दाभिधेयत्वं कस्य नास्ति शब्दाभिधेयत्वं कस्य तत्र निर्णीतम्। अनन्तरं वस्तुस्ति किम् इति श्लोकेन किमुच्यते, तदेव अन्यथाभूतत्वं नियामकम् इत्युच्यते नास्ति शब्दाभिधेयत्वे इति। वस्तुस्ति किम् कुत्रचित् आदिमध्यपर्यन्तहीनं सततैकरूपम्। यच्च अन्यथात्वं विजयाति भूयः न तत्तथा तत्र कुतो हि तत्त्वम्। यच्च अन्यथात्वं विजयाति भूयः न तत्तथा तत्र कुतो हि तत्त्वम् इति श्लोकेन किमुच्यते, सततैकरूपतया अस्तिशब्दवाच्यत्वे सति पूर्वार्धोक्तस्य तदभावस्य नास्ति शब्दाभिधेयता हेतुत्वसिद्धिः इति अस्ति। वस्तुस्ति किं कुत्रचित् आदिमध्यपर्यन्तहीनं सततैकरूपम्। आदिमध्यपर्यन्त कुत्रचित् आदिमध्यपर्यन्तहीनं सततैकरूपम् अचिद्वस्तु अस्ति किं तथा नास्ति। अतः नास्ति शब्दाभिधेयतायां हेतुः तदभावः अत्र उक्तः। किम् इत्यनेन अभावः उक्तः। कुत्रचित् आदिमध्यपर्यन्तहीनं सततैकरूपम् अचिद्वस्तु अस्ति किम् इति कथनेन किम् अस्ति किम् इत्यनेन तदभावः उक्तः। यच्चान्यथात्वम् एवं च पूर्वार्धे अस्तिशब्दाभिधेयो हि भाष्यम् अस्तिशब्दाभिधेयो हि आदिमध्यपर्यन्तहीना सततैकरूपपदार्थः तस्य कदाचिदपि नास्ति बुद्धि अनर्हत्वात्। तत्त्वं हि अत्र नास्ति, तत्त्वं हि अत्र नास्ति, अतः नास्ति शब्दाभिधेयत्वम्। नास्ति शब्दाभिधेयत्वम् एवं भाष्यस्य अन्वयः। यच्चान्यथात्वं विजयाति भूयः न तत्तथा तत्र कुतो न तत् तथा तत्र कुतो हि तत्त्वम् इत्यस्ति। तत् तत्त्वम् इत्यस्य अस्तित्वम् इति अर्थवर्णनम् अस्माभिः कृतम्। यच्च अन्यथात्वं विजयाति इत्यस्य व्याख्यानं यद्वस्तु प्रतिक्षणम् अन्यथात्वं याति तत् वस्तु तत् उत्तरावस्था प्राप्य पूर्वावस्थां जहातीति
तस्य पूर्वावस्थायाम् उत्तरावस्थायां न प्रतिसन्धानमस्ति न तत्त्वम् इत्यस्य प्रतिसन्धानम् इत्यर्थः न तत्त्वम् इत्यस्य प्रतिसन्धानभावः इति व्याख्या इदानीं भाष्यं तु अनुसृतमस्ति पूर्वार्धेन तत्र किमिति पदेन नास्तित्वं लब्धं किमः क्षेपे किल तत्र नास्तित्वं लब्धम् उत्तरार्धेन योऽर्थः उच्यते सः अर्थः भाष्यकारेण उक्तः वर्तते यद्वस्तु प्रतिक्षणम् अन्यथात्वं याति यच्च अन्यथात्वं द्विजयाति तत् उत्तरावस्था प्राप्त्या पूर्वपूर्वावस्थां जहातीति तस्य पूर्वावस्थस्य उत्तरावस्थायां न प्रतिसन्धानं तथा इति पदमस्ति किल तथा भूयः तत् इत्यस्य तद् उत्तरावस्था तद्वस्तु उत्तरावस्थायां उत्तरावस्था प्राप्त्या पूर्वावस्थां जहातीति तथा भवतीति तत्र उत्तरावस्थायां कुतः तत्त्वं तस्य उत्तरावस्थायां कुतः तत्त्वम् अनुसन्धानं पूर्वावस्था अनुसन्धानं कथं भवति तथा हि उपलभ्यते इत्यत्र इत्याह एवमेव उपलभ्यते मयि घटत्वमिति जनैः स्वकर्मस्तिमितात्मनिश्चयैः तस्य स्वकर्मणा देवमनुष्यादिभावेन स्तिमित आत्मनिश्चयैः अहं देवः अहं मनुष्यः ब्राह्मणः इति स्वकर्मणा ज्ञानं भवति आत्मनिश्चयः न भवति देवमनुष्यादिभावेन स्तिरोहित आत्मनिश्चयैः स्वभोग्यभूतम् अचिद्वस्तु प्रतिक्षणम् अन्यथाभूतम् आलक्ष्यते अनुभूयते आलक्ष्यते ब्रूहि किमत्र वस्तु इति एवं सति किमपि अचिद्वस्तु अस्ति शब्दार्थम् आदिमध्यपर्यन्तहीनं सहदैवम् आलक्षितमस्ति किम् न ह्यस्ति इत्यभिप्रायः इदानीम् अर्थः उक्तः किमपि अचिद्वस्तु अस्ति शब्दार्थम् आदिमध्यपर्यन्तहीनं सहदैवम् आलक्षितं किम् न ह्यस्ति इत्यभिप्रायः यस्मादेवं तस्मात् ज्ञानस्वरूप आत्मव्यतिरिक्त अचिद्वस्तु कदाचित् क्वचित् केवल अस्तिशब्दवाच्यं न भवतीत्याह तस्मान्न विज्ञानमतेऽस्ति किञ्चित् क्वचित् कदाचित् द्विजवस्तु जातम् आत्मा तु सर्वत्र ज्ञानैकाकारतया देवादिभेदप्रत्यनीकस्वरूपोऽपि देवादिशरीरप्रवेशहेतुभूत सुकृतविविध कर्ममूल देवादिभेदभिन्न आत्मबुद्धिभिः तेन रूपेण बहुधा अनुसंहित इति तद्भेदानुसन्धानम् आत्मस्वरूपप्रयुक्तमित्याह विज्ञानमेकम् इति भेदानुसन्धानम् आत्मस्वरूप विज्ञानमेकं निजकर्मभेद विभिन्नचित्तैः बहुधापि भेदम् आत्मस्वरूपं तु कर्मरहितं तत एव मलरूपं प्रकृतिस्पर्शरहितं तत्र बहुधापि भेदम् इति अस्ति किल कर्मरहितम् इति विमलम् इति शब्दस्य व्याख्या तत एव मलरहितं मलरूपप्रकृतिस्पर्शरहितं यतः कर्मरहितम् अतः प्रकृतिस्पर्शरहितं कर्म अस्ति चेत् प्रकृतिस्पर्शः भवति ततश्च तत्प्रयुक्त शोक मोह लोभाद्याशेष हेय गुण असंगी तत्प्रयुक्त शोक मोह लोभादि अशेष संगी भवति निरस्त संगम ज्ञानं विशुद्धं विमलं विशोकम् अशेष लोभादि निरस्त संगम एकं सदैकं परमः परेशः स वासुदेवा न यतोऽन्यदस्ति इति उपचय अनर्हतया एकं
एकमिति शब्दः अशेष मोहादि लोभादि निरस्त संगम अनन्तरम् एकं सदैकम् एकम् उपचय अपचय अनर्हतया एकं सदैकरूपं तदेव सदैकरूपं तच्च वासुदेव शरीरमिति तदात्मकम् एकं सदैव वासुदेवः इति अस्ति किल न वासुदेवो न सवासुदेवो न यतोऽन्यदस्ति इति वासुदेवः इत्यस्ति वासुदेव शरीरं तदात्मकं वासुदेवात्मकम् अतदात्मकस्य क्वचिदपि अभावमाह ज्ञानं विशुद्धं वासुदेवात्मक शरीरम् इति अर्थवर्णनं कृतं सवासुदेवः न यतोऽन्यदस्ति इत्यस्ति सद्भावे एवं यदनन्तरं ज्ञानं विशुद्धम् इति अतदात्मकस्य कस्यचिदपि अभावात् इत्याह ज्ञानं विशुद्धम् इति अन्यत् नास्ति भिन्नाकारकं नास्ति अन्यत् नास्ति इति श्लोके उक्तं स वासुदेवः यतः अन्यत् नास्ति यतः वासुदेवात् अन्यत् यतः नास्ति तदेव अत्र उच्यते अतदात्मकस्य कस्यचित् अपि अभावात् इत्याह यतः यतः इति पंचमी अस्ति किल अतः अतदात्मकस्य कस्यचित् अभावात् इत्याह ज्ञानं विशुद्धम् इति ज्ञानं विशुद्धम् इति श्लोकारम्भः ज्ञानं विशुद्धं विमलं विशोकम् अशेषलोभादि निरस्तसङ्गम् इति अनन्तरं चिदंशः सदैकरूपतया सदा अस्तिशब्दावाच्यः अचिदंशस्तु क्षणपरिणामित्वेन सर्वदा नाशगर्भ इति सर्वदा नास्ति शब्दाभिधेयः एवं रूप चिदचिदात्मकं सर्वं जगत् वासुदेव शरीरं तदात्मकमिति जगद्याथात्म्यं संयुक्तमित्याह संभाव एवम् इति अत्र सत्यम् असत्यमिति यदस्ति यन्नास्ति इति प्रक्रान्तस्य उपसंहारः तत्र यदस्ति यन्नास्ति च विप्रवर्या इति आरम्भः कृतः अत्रापि सद्भाव एवं भवता मयोक्तः ज्ञानं यथा सत्यम् असत्यम् अन्यते पूर्वं असत्यत्युक्तं यदस्ति यन्नास्ति इत्युक्तं तदेव सत्यम् असत्यम् इत्युच्यते सद्भाव एवं भवता मयोक्तः इति एवञ्च ज्ञानैकाकारतया समं सद्भाव एवं भवता मयोक्तः ज्ञानं यथा सत्यं ज्ञानं तु सत्यं ज्ञानैकाकारं सत्यम् अन्यत् सर्वम् असत्यं देवमनुष्याद्याकार सर्वोऽपि असत्य एतत् सर्वोऽपि आगन्तुकत्वा असत्यः एतत् ज्ञाने पूर्वमेव उक्तमस्ति एतत्तु यत् संव्यवहारभूतं तत्रापि चोक्तं भुवनाश्रितं ते पूर्वक्षिणा संव्यवहारभूतं व्यावहारिकं भुवनाश्रितं सत्यत्वं भवति इति व्याख्यातम् एतैः व्याख्यानं क्रियते भुवनाश्रितं यद् देवमनुष्याद्याकारेण व्यवहारभेदं यद्वर्तते भुवनाश्रितं भुवने देवमनुष्यादि रूपेण व्यवहारार्हं यद्यद्वस्तु नाम अचेतनवस्तु यद्वर्तते तत्सर्वमपि एतत्तु यत् संव्यवहारभूतं तत्रापि च उक्तं किम् उक्तं कर्मैव हेतुरित्युक्तं संकल्पकरो तत्रापि संकल्पकरो फलानि जानीहि विज्ञानविजृम्भितानि वैविध्य अनुसन्धानेन विजृम्भितानि तानि संकल्पतरोः फलानि एकीकृत्य अनुसन्धानस्य फलानि एकीकृत्य अनुसन्धानं किं प्रयुक्तं कर्म प्रयुक्तम् एतत्तु यद् इति तदेव वर्णोति यज्ञः पशुः इति अयं तु अन्तिमश्लोकः यज्ञः पशुः इति श्लोकः यज्ञः पशुः वह्निः अशेषऋत्विक् सोमः सुर स्वर्गमयश्च कामः इत्यादि कर्माश्रित मार्गदृष्टं भूरादिभोगाश्च फलानि तेषां तत्र ये तावत् एवं पश्यन्ति कर्मणा वैविध्यानुसन्धानवन्तः भवन्ति तेषां यज्ञः
पशुः वह्निः अशेषदत्विक् सोमः सुरा कृतवयः कामः इत्यादि कामाश्रित मार्गदृष्टं भूलादि भोगाः फलानि भवन्ति किल एतत् पुण्यकर्म विषये किल सर्वम् उच्यते पुण्यकर्माणि ये कुर्वन्ति ते किं कुर्वन्ति अयं यज्ञः पशुः वह्निः ऋत्विक् तस्य फलमिदं स्वर्गादि फलम् इत्यादिकं तेषां भवति इति विवृणोति अन्ते उच्यते जगद्याथात्म्यज्ञानप्रयोजनं किं जगतः यथार्थतया यथावत् ज्ञानं किं प्रयोजनकं मोक्ष उपाय यतनं मोक्षोपाये प्रयत्नः भविष्यति जगत् यथावत् ज्ञायते चेत् मोक्षोपाये प्रयत्नः भवति यच्चैतत् भुवनगतं मया तवोक्तं यच्चैतत् भुवनगतं मया तव उक्तं सर्वत्र व्रजति हि तत्र कर्मवश्यः भुवनगतं यद्यद् वस्तु जातं मया उक्तं यज्ञं पशु इत्यादिकं तत्र कर्मवश्यः सर्वत्र व्रजति ज्ञात्वा एतद् ध्रुवम् अचलम् इदं ध्रुवम् अचलं सदा एकरूपम् इति यदा जानाति आत्मविषये कुर्याद् विशति येन तत् कुर्यात् तदानीं सः किञ्चित् कार्यं कुर्यात् येन सः वासुदेवं विशति वासुदेवं प्राप्नुयात् तत्र सः प्रयत्नं कुर्यात् इति साक्षात् उक्तमस्ति यच्चैतत् भुवनगतं मया तव उक्तं द्विज इति आरब्धमस्ति द्विज उक्तं सर्वत्र व्रजति हि तत्र कर्मवश्यः तत्र सर्वत्रापि व्रजति अनुभवति ज्ञात्वा एतद् ध्रुवम् अचलं तत्र ध्रुवम् अचलं सदा एकरूपं तत्र स्वरूपतः गुणतः च एकरूपं वर्तते सदा एकरूपं ध्रुवम् अचलम् इत्यनेन ध्रुवम् इत्यनेन स्वरूपतः एकरूपम् अचलम् इत्यनेन गुणतः एकरूपम् उच्यते ध्रुवं नाम आत्मा तथैव तिष्ठति इति अर्थः नास्ति जीवात्मविषये उच्यते ध्रुवम् अचलं सदा एकरूपं ज्ञात्वा तदानीं येन वासुदेवं सः विशति तत् कुर्यात् अतः ध्रुवत्वं तावत् जीवात्मपरत्वे कदाचित् क्लेशकरं भवेत् जीवात्मा ध्रुवः नास्ति उत्क्रान्तिदत्यागतीनाम् इत्यादिषु सूत्रे स्पष्टमस्ति तस्य उत्क्रान्त्यागी वर्तते ध्रुवत्वं नाम एकरूपत्वे हेतुभूतं ध्रुवत्वम् उच्यते सदैकरूपत्वे हेतुभूतं ध्रुवत्वं स्वरूपतः एकरूपत्वम् इत्यर्थः अत्र पश्यन्तु अत्र कुत्रापि निर्विशेषब्रह्मणि तन्निष्ठम् अज्ञानं सत्सदनुवचनीयम् इत्यत्र जगत् तादृश अज्ञानकल्पितम् इत्यत्र अनुगुणं फलं किमपि नास्ति भवता अस्ति नास्ति पदमेव स्वीकृत्य विचारः क्रियते सत्यम् असत्यम् इति पदद्वयम् आश्रित्य परन्तु सम्पूर्णं प्रकरणम् यदि पश्यते तर्हि सत्य असत्य शब्दौ अस्ति नास्ति शब्दौ च सत्यत्व मिथ्यात्वपरौ न भवतः अस्ति नास्ति शब्दाभिधेयं चिदचिदात्मकं कृत्स्नं जगत् परमस्य परेशस्य परस्य ब्रह्मणोः कार्यत्वेन तदात्मकं ज्ञानैकाकारस्य आत्मनः देवादि विविध आकार अनुभवे अचित् परिणामे च हेतुः वस्तु याथात्म्य ज्ञान विरोधी क्षेत्र ज्ञानां कर्मैव इति प्रतिपादनं वर्तते कर्म निज कर्म इति तत्र शब्दः वर्तते तत्र वस्तु याथात्म्य ज्ञानस्य विरोधी यत् क्षेत्रज्ञानां कर्म तदेव परिणामे विविध अनुभवे च कारणम् इत्युक्तम् अस्ति नास्ति सत्यासत्य शब्दानां
सदस अनिर्वचनीय वस्तु अभिधान सामर्थ्यमपि नास्ति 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 असत्य शब्दौ अस्ति सत्य शब्द विरोधिनौ नास्ति इत्युक्तौ अस्ति विरोधः ज्ञायते असत्य इत्युक्तौ सत्यं न भवति सहसत् विलक्षणम् इति अर्थः नास्ति शब्दस्य कथमर्थः अतश्च ताभ्याम् असत्वं हि प्रतीयते न अनिर्वचनीयत्वं नास्ति शब्देन असत्य शब्देन च ताभ्यां न अनिर्वचनीयत्वं प्रतीयते अत्र च अचिद्वस्तुनि नास्ति असत्य शब्दौ न तुच्छत्व मिथ्यात्व परौ प्रयुक्तौ अपि तु विनाशित्वपरौ कुतः वस्तुस्ति किं मयि घटत्वम् इति तत्रापि विनाशित्वमेव हि उपादितं न निष्प्रमाणकत्वं तुच्छत्वं तु न उपादितं ज्ञानबाध्यत्वं वा उपादितम् एकेन आकारेण एकस्मिन् काले अनुभूतस्य कालान्तरे परिणामविशेषेण अन्यथा उपलब्ध्या नास्तित्व उपादन स्वयं पुराण उपादेति यच्चान्यथात्वं विजयाति भूयः न तथा तस्य कुतो हि तत्त्वम् अत्र इदमेव उच्यते अत्र तुच्छत्वं नाम प्रमाणसम्बन्ध अनर्हत्वं बाधः वर्तते यद्देशकाल सम्बन्धितया यद् अस्ति इति उपलब्धं तस्य तद्देशकालादि सम्बन्धितया नास्ति इति उपलब्धिः बाधः कालान्तरे अनुभूतस्य कालान्तरे नास्ति इति उपलब्धिः तत्र बाधः न भवति परिणामस्थले कालान्तरे उपलब्धस्य तत्र किं वस्तुस्ति किं आदिमध्यपर्यन्तहीनम् इत्यत्र उत्तरावस्थस्य उत्तरावस्थायाम् आपन्नस्य पूर्वावस्था प्रतिसन्धानं नास्ति इति न तत्त्वम् इति पदद्वयेन उक्तं किल तत्र प्रतिसन्धानं नास्ति किल इति चेत् उत्तरावस्थायां स्थितस्य पूर्वावस्थायाः अभावज्ञानमस्ति इति मन्यता पूर्वावस्थायाः प्रतिसन्धानं नास्ति पूर्वावस्थायाः अभावः प्रतिसन्धीयते इत्यपि स्वीक्रियताम् प्रतिसन्धीयते तस्मिन् काले तस्मिन् देशे प्रतिसन्धीयते चेदपि यस्मिन् काले यस्मिन् देशे इदम् अनुभूतं तत्कालावच्छेदेन तद्देशावच्छेदेन तदभावस्था प्रतिसन्धीयते किल अतः बाधितत्वं तु नास्ति यतः कालभेदेन विरोधः नास्ति अतः न मिथ्यात्वम् केवलं नास्ति इत्यवगतिमात्रं न बाधः यद्देशकालसम्बन्धितया यद्वस्तु अवगतं तस्य वस्तुनः तद्देशकालावच्छिन्नाभावप्रतियोगित्वज्ञानमेव बाधः यदुक्तं भवति ज्ञानस्वरूपम् आत्मवस्तु आदिमध्यपर्यन्तहीनं सहजैकरूपमिति स्वतः सदा अस्तिशब्दवाच्यम् अचेतनं तु क्षेत्रज्ञभोग्यभूतं तत्कर्मानुगुणपरिणामि विनाशीति अचेतनं तत्कर्मानुगुणपरिणामि विनाशीति परिणामी इत्यस्य व्याख्यानं विनाशीति अथवा परिणामी इति विवरणं विनाशी इति विवरणीयम् विनाशी इत्यस्य विवरणं तत्कर्मानुगुणपरिणामी इति भवति पृष्टं किल समुद्रतरङ्गादीनां विषये सर्वत्र अचेतनपदार्थाः परिणामं प्राप्नुवन्ति चेत् चेतनकर्मानुगुण्येनैव प्राप्नुवन्ति सर्वदा नास्त्यर्थगर्भमिति नास्त्यर्थगर्भः नास्त्यर्थः परिणामः तद्घटितम् अचेतनं वस्तु इति नास्ति असत्यशब्दाभिधेयमिति यथोक्तम् महान् कालः भवति किल प्रलयकालः तस्मिन् काले प्रकृतेः परिणामः अस्ति न वा प्रकृतेः परिणामः अस्ति तत् सः परिणामः तत्र किं भवति समानजातीयपरिणामः इदानीं विषमपरिणामः भवति किल प्रकृतेः महतः अहङ्कारः इति रीत्या विषमपरिणामः इदानीं भवति किल तादृश विषमपरिणामः न भवति
एवं समानजातीयपरिणामः भवत्येव एतत् प्रकृतेः परिणामास्पदत्वं परन्तु तं परिणामं प्रति चेतनकर्म न कारणं चेतनकर्म न कारणं तथा प्रभृति यः परिणामः तत्र चेतनकर्म